भवानी शंकरौ वंदे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ति सिद्धाः स्वान्तस्थमीश्वरम् मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। भगवन्तं श्रीकृष्णं नमस्कृत्य सम्प्रति अद्यतनीनं पाठम् इदानीं प्रारम्भयामि। वयम् अद्य दशः श्लोकः वर्तते अत्र। अत्रापि दिलीपस्य विशेषता उक्ता अस्ति। कथं भूतः दिलीपः अस्ति तर्हि वयम् इदानीं पठामः। आकारसदृशप्रज्ञः प्रज्ञया सदृशागमः आगमैः सदृशारम्भ आरम्भ सदृशोदयः। पठने इदानीं अहं वदामि। ज्ञा और ज्य इत्यनयोः स्थितिः समाजे दृश्यते। आर्यसमाजदृष्ट्या ज्ञ इत्यस्य उच्चारणं ज्य क्रियते। सनातनदृष्ट्या तु ज्ञ इत्यस्य ज्य इत्यस्य स्थाने ज्ञ। द्वयोः मतम् अस्ति भिन्नं। तद्विषये वयं न गच्छामः। वयम् एवमपि पठितुं शक्नुमः। आकारसदृशो प्रज्ञः प्रज्ञया सदृशागमः आगमैः सदृशारम्भ आरम्भ सदृशोदयः आरम्भ सदृशोदयः। पश्यन्तु अत्र प्रथमं तावत् अस्माभिः चेतव्यानि संयुक्तपदानि। कानि सन्ति संधियुक्तपदानि? पश्यन्तु। आकारसदृशप्रज्ञः इत्यत्र नास्ति संधि। प्रज्ञया सदृशागमः अत्र संधि अस्ति परन्तु समासे संधि वर्तते। आगमे सदृशारम्भ आगमे इत्यत्र स्वतन्त्रपदम्। सदृशारम्भ इत्यत्र संधि वर्तते परन्तु समासे संधि अस्ति। आरम्भ सदृशोदयः इत्यत्रापि संधि वर्तते परन्तु संधि कः संधि? स्वतंत्र रूपेण संधि नैव अस्ति अपितु समासे संधिः वर्तते। तत्र वयं पश्यामः कानि सन्ति तत्र पुनः अस्य अन्वयं वयं कुर्मः। प्रथमस्तावत् पश्यन्तु एतानि त्रीणि तत्र चत्वारि पदानि सन्ति। यानि पदानि वस्तुतः राज्यः दिलीपस्य विशेषणत्वेन प्रयुक्तानि सन्ति। पश्यन्तु आकारसदृशप्रज्ञः पुनश्च प्रज्ञया सदृशागमः आगमैः सदृशारम्भः आरम्भ सदृशोदयः। मुख्य रूपेण आकार सदृशप्रज्ञः सदृशागमः सदृशारम्भ आरम्भ सदृशोदयः। सदृशारम्भ और आरम्भ सदृशोदयः इत्यनयोः मध्ये स्वतन्त्रपदयोः मध्ये संधि वर्तते विसर्ग संधि। यदा वयं पृथक् कुर्मः तदा सदा सदृशारम्भः आरम्भ सदृशोदयः एवं भविष्यति। अत्र संधि वर्तते। केवलम् एकस्मिन् पदे वर्तते स्वतंत्र रूपेण द्वयोः पदयोः वर्तते आरम्भ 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 आरम्भ। सदृशारम्भ इति पदस्य अन्ते आरम्भ पदं वर्तते आरम्भः पदमस्ति। पुनश्च आरम्भ सदृशोदयः इति पदस्य प्राक् आरम्भ इति एव पदम् आगच्छति। अतः द्वयोः संधिः सञ्जाता। अत्र विसर्ग संधिः अस्ति विसर्गस्य लोपः सञ्जातः वर्तते। अतः यदा पृथक् कुर्मः तदा सदृशारम्भः आरम्भ सदृशोदयः एवं भविष्यति। अत्र पश्यन्तु दिलीपस्य कृते अत्र चत्वारि पदानि विशेषणत्वेन प्रयुक्तानि।
अतः यदा वयम् अस्य अन्वयं कुर्मः तावत् पूर्वम् अस्माभिः दिलीप इति दिलीपः इति पदं प्राक् प्रयोज्यम् आनेयम्। अतः प्रारम्भे दिलीपः कथं भूतः आकारसदृशप्रत्ययः। पुनश्च कथं भूतः प्रत्यया सदृशागमः। पुनश्च कथं भूतः आगमैः सदृशारम्भः। पुनश्च कथं भूतः आरम्भसदृशोदयः आसीत्। एवम् अन्वयं वयं कुर्मः। अत्र अन्वयकरणे नास्ति क्लिष्टता, सरलता वर्तते। यथा अत्र पदानि प्रयुक्तानि सन्ति श्लोके तथा एव अस्माभिः अन्वये तत्क्रमेण अस्माभिः प्रयोक्तुं शक्यते। वयं तस्य प्रयोगं कुर्मः। पश्यन्तु, दिलीपस्य आनयनं करणीयं। दिलीप इति पदस्य आनयनम् अत्र करणीयं पूर्वे, यतोहि अत्र एतानि सर्वाणि पदानि एव दिलीपस्य कृते समागतानि सन्ति। अतः तस्य विशेषणत्वेन प्रयुक्तानि सन्ति। अतः किं करणीयं? पूर्वम् अन्वये दिलीप इति पदस्य आनयनं करणीयं। यतोहि दिलीपः अत्र अस्य वाक्यस्य कर्ता अस्ति। पुनश्च क्रिया तु नास्ति, परन्तु तथापि अस्माभिः क्रिया आसीत् इति पदस्य, आसीत् इति क्रियायाः आनयनम् अन्ते च करणीयम्। पश्यन्तु, दिलीपः कथं भूतः आसीत् तथा आकारसदृशप्रत्ययः, प्रत्यया सदृशागमः, आगमैः सदृशारम्भः, आरम्भसदृशोदयः आसीत्। एवं भूतः अन्वयः भविष्यति। अतीव सरलः श्लोकः वर्तते। अन्वयकरणे समस्या न भवति। अनुष्टुप् छन्दसि किं भवति? तत्र सर्वम् आहत्य 32 अक्षराणि भवन्ति। तत् 32 वर्णाः भवन्ति। अतः एतत् छन्दः अतीव लघुछन्दः भवति। एतदर्थमेव अन्वये नास्ति समस्या, यतोहि पदानाम् अपि न्यूनता भवति। पदानां न्यूनत्वे सति किं भवति? अन्वयकरणे तादृशी क्लिष्टता नैव भवति। परन्तु यत्र कविः स्वयमेव सारल्येन एव तत्र पदानां प्रयोगः कृतः, कविना कृतः यदि, तर्हि तत्र इतोपि क्लिष्टता नास्ति, तत्रापि इतोपि सरलता भवति। पश्यन्तु, अत्र वयं किमपि न करिष्यामः। यथा पदानि अत्र आगतानि सन्ति तानि एव पदानि सरलतया तथा एव स्वरूपेण अत्र अस्माभिः अन्वये स्थापितव्यानि। क्रमशः तत्र अस्माभिः प्रयोगः तेषां कर्तव्यः एवमाशयः। तो दिलीपः इति पदस्य आनयनं निश्चयेन करणीयं, यतोहि दिलीपस्य विशेषणानि। आसीत् इति क्रियायाः आनयनम् इतोपि करणीयं, यतोहि एतदर्थं करणीयं, क्रियायाः अभावे वाक्यं किं पूर्णं न भवति। अतः वाक्यस्य पूर्णा एव आसीत् इति क्रियायाः समायोजनम् अत्र अस्माभिः करणीयम्। पश्यन्तु, अस्मि, आसीत् इत्यादि क्रियाणां किं कविभिः काव्ये यदि प्रयोगः न क्रियते चेत् तर्हि तस्य आनयनं विधेयम्। अतः आसीत् इति क्रियायाः आनयनं करणीयं। तत्र नास्ति क्लिष्टता, नास्ति किमपि काठिन्यम्। अत्र वयं कानि सन्ति समस्तपदानि, तेषां चयनं वयं करिष्यामः। प्रथमं पदं वर्तते आकारसदृशप्रत्ययः, द्वितीयं पदमस्ति सदृशागमः, तृतीयं पदमस्ति सदृशारम्भः, चतुर्थं पदं वर्तते आरम्भसदृशोदयः। अत्र एतानि चत्वारि एव समस्तपदानि सन्ति। यदि वयं विग्रहं कुर्मः
तर्हि कथं भूतः विग्रहः भविष्यति एकवारं पश्यन्तु। आकार सदृश प्रज्ञा, सदृशी प्रज्ञा यस्य सः, सदृशी प्रज्ञा यस्य सः इति सदृश प्रज्ञा। अत्र बहुव्रीहि समासः। सदृशी प्रज्ञा, सदृशी प्रज्ञा यस्य सः, सदृशी प्रज्ञा यस्य सः इति सदृश प्रज्ञः। अत्र दिलीपस्य विशेषतां वदति इदं पदम्, एतदर्थम् अत्र बहुव्रीहि समासः अस्ति। दिलीपः अन्यपदार्थः। अत्र प्रयुक्तानि यानि अत्र प्रयुक्तानि यानि पदानि सन्ति तानि एव दिलीपस्य विशेषतां वदन्ति। एतदर्थमेव अत्र बहुव्रीहि समासः वर्तते। पुनश्च आकार और सदृश प्रज्ञा इत्यनयोः समासः भवति। आकार पुनश्च सदृश प्रज्ञा, सदृश प्रज्ञा इत्यस्मिन् बहुव्रीहि समासः। पुनश्च आकार इति पदेन सह सदृश प्रज्ञस्य समासः यदा भवति तत्र तृतीय तत्पुरुष समासः भवति। यदा वयं विग्रहं कुर्मः तदा किं भविष्यति? आकारेण सदृश प्रज्ञः इति आकार सदृश प्रज्ञः। तो पुनश्च प्रथमं तावत् बहुव्रीहि समासः और पुनश्च आकार और सदृश प्रज्ञ इत्यनयोः यदा समासः भविष्यति तत्र तृतीय तत्पुरुष समासः भविष्यति। अतः आकारेण सदृश प्रज्ञः, आकार सदृश प्रज्ञः। सदृशी प्रज्ञा यस्य सः इति सदृश प्रज्ञः, आकारेण सदृश प्रज्ञः, आकारेण सदृश प्रज्ञः। एवं पुनश्च पश्यन्तु, प्रज्ञया सदृशागमः। अत्र सदृशागमः अत्र समस्तपदम्, इदं पदं समस्तपदं वर्तते। पश्यन्तु, अत्र पूर्वस्मिन् पदे आकार शब्दस्य समासः साक्षात् कृतः वर्तते सदृश प्रज्ञ इति पदेन सह, सदृश प्रज्ञः इति पदेन सह तत्र समासः कृतः। परन्तु अत्र कविना प्रज्ञया इति पदं पृथक् रूपेण प्रयुक्तं वर्तते। अतः पश्यन्तु, प्रज्ञया सदृशागमः, प्रज्ञया इत्यस्मिन् तृतीया। यदा वयम् आकार इति पदं विग्रहे दृष्टवन्तः तदा आकार इत्यस्मिन् पदे अपि तृतीया विभक्तौ अस्माभिः तस्य विग्रहः दृष्टः। अत्र किं कृतवान् कविः? अत्र प्रज्ञा इति पदस्य पृथक् कृत्वा प्रयोगं कविः कृतवान् अत्र। अतः प्रज्ञा इति स्वयमेव पृथक् शब्दः वर्तते। पुनश्च सदृशागमः अत्र पश्यन्तु, सदृशागमः सदृशः आगमः यस्य, सदृशः आगमः यस्य सः सदृशागमः इत्यत्रापि बहुव्रीहि समासः अस्ति। पुनश्च आगमैः आगम शब्दस्य पुनः प्रयोगः कृतः। आगमस्य प्रयोगः सदृशागम इत्यस्मिन् पदे कृतः कालिदासेन। पुनश्च तृतीये चरणेपि आगमैः इति पदस्य प्रयोगः कृतः। तो आगमैः इत्यस्य पृथक् प्रयोगः न कृतः, अपि तु भिन्नरूपेण प्रयोगः कृतः। अतः यथा वयं पश्यामः, विग्रहं कुर्मः तर्हि सदृशारम्भः इति समष्टिपदस्य विग्रहम् अद्य इदानीं वयं करिष्यामः। पश्यन्तु कथं भूतः विग्रहः भविष्यति। सदृशारम्भः, सदृशः आरम्भः यस्य सः सदृशारम्भः। सदृशारम्भः कः? दिलीपः। आकार सदृश प्रज्ञः कः? दिलीपः। प्रज्ञया सदृशागमः कः? दिलीपः। आगमैः सदृशारम्भः कः? दिलीपः। पुनश्च आरम्भ सदृशोदयः, आरम्भ सदृशोदयः इत्यस्मिन् अपि
समासः अस्ति। यथा अस्माभिः यः समासः अस्माभिः आकारसदृशप्रत्ययः इत्यस्मिन् दृष्टः तथा भूतः समासः आरम्भसदृशोदयः इत्यस्मिन् पदे अपि वर्तते। पश्यन्तु, आरम्भसदृशोदयः विग्रहः कथं भूतः भविष्यति? सदृशः आरम्भः यस्य सः, सदृशः उदयः यस्य सः सदृशोदयः, पुनश्च आरम्भेण सदृशोदयः इति आरम्भसदृशोदयः। पुनः प्रथमं तावत् बहुव्रीहिसमासः, सदृशः उदयः यस्य सः सदृशोदयः, आरम्भेण सदृशोदयः इति आरम्भसदृशोदयः। बहुव्रीहिसमासः तृतीया तत्पुरुषसमासः। इदानीं पश्यन्तु, सदृशागमः इत्यत्र सदृश आगम, यदा वयम् अद्य पूर्वम् अस्माभिः विग्रहः कृतः अस्ति, सन्धिविषये अहम् इदानीं वच्मि। सदृशागमः, सदृश आगमः, अत्र दीर्घसन्धिः कृतः अस्ति। अकः सवर्णे दीर्घः इति तस्य सूत्रं वर्तते। पुनश्च सदृशारम्भः इत्यत्रापि दीर्घसन्धिः अस्ति। पुनश्च आरम्भसदृशोदयः, सदृशोदयः, सदृश उदयः इत्यत्र गुणसन्धिः वर्तते। सूत्रं किमस्ति? आत्गुणः। अत्र वयं कानि सन्ति समस्तपदानि वयं दृष्टवन्तः। पश्यन्तु, एकम् इतोपि वैशिष्ट्यं वर्तते अस्मिन् श्लोके। यदहं पश्यामि तदहं वदामि। पश्यन्तु, कालिदासेन अस्य श्लोकस्य प्रारम्भे आकारसदृशप्रत्ययः इत्यस्य प्रयोगः कृतः। पुनश्च अन्ते आरम्भसदृशोदयः। पश्यन्तु, प्रथमं पदं समस्तपदं प्रयुक्तं कालिदासेन और अन्तिमं पदं समस्तपदं प्रयुक्तं। तत्र एकस्मिन्नेव पदे अष्टौ वर्णाः तत्र समागताः सन्ति। पूर्वं प्रथमे पदे अपि अष्टवर्णाः समागताः सन्ति, समानरूपेण अत्र सन्ति। आकारसदृशप्रत्ययः इत्यस्य प्रारम्भः कालिदासेन आकारेण सह क्रियते और आरम्भसदृशोदयः इति पदस्य अपि प्रारम्भः आ इति माध्यमेन आकारेण क्रियते। वर्णाः समानाः। यस्य वर्णस्य प्रारम्भः भवति तत्र सः एव वर्णः समानः वर्तते। और समानस्थौ अत्र समानरूपेण इयं स्थितिः अतीव मनोहरा अस्ति, अतीव सुन्दरा वर्तते। तत्र भिन्ने द्वितीये और चतुर्थे च अत्र सदृशशब्दयोगेन किं भवति? का भवति? तृतीया विभक्ति भवति। समः सदृश इत्यनयोः पदयोः योगेन तृतीया विभक्ति भवति। अतः अत्र सदृशशब्देन सदृशशब्दस्य योगेन प्रज्ञा आगम इत्यनयोः पदयोः तत्र किं तृतीया विभक्ति कृता वर्तते। यदा वयम् आरम्भ और पुनश्च आकार पुनश्च आरम्भ इति प्रथम चरणस्य प्रथम शब्दं पश्यामः, अन्तिम चरणस्य प्रथम शब्दं पश्यामः, तदा यदा वयं विग्रहं कुर्मः तस्मिन् क्षणे एतस्मिन् शब्दे तृतीया विभक्तेः एकवचनस्य प्रयोगः क्रियते, है न? आकारेण सदृशारम्भः, आकारेण सदृशप्रत्ययः, आरम्भेण सदृशोदयः। एवं तो तत्र सदृश शब्दस्य प्रभावः वर्तते। इदानीं पश्यन्तु, वयं एतेषां पदानां विशेषण विशेषभावसम्बन्धः तु ज्ञायते। पूर्वं मया उक्तमस्ति। अत्र सन्ति
सर्वाणि एव पदानि यथा आर काकार सदस्य प्रत्ययः इति दिलीपस्य विशेषणम् असदशागमः इति दिलीपस्य विशेषणम् प्रज्ञा इति कस्य प्रज्ञा तु सहायकरूपेण सदृशागमः इति पदस्य कृते वर्तते आगमः इति पदमपि सदशारम् इति पदस्य कृते वर्तते परन्तु सदशारम् इति पदं दिलीपस्य कृते अस्ति एवम् अत्र अवगन्तव्यम् अत्र वयं परिचयं स्वीकुर्मः आकारसदस्यप्रज्ञा सारल्यमस्ति अत्र प्रातिपदिकं किम् अस्ति आकारसदस्यप्रज्ञे अजन्तकारान्त पुल्लिङ्गशब्दः तस्य रूपाणि रामवत् चलन्ति अत्र प्रथमा विभक्तौ एकवचनमस्ति अत्र प्रथमा विभक्ति एकवचनम् अस्ति प्रज्ञया प्रज्ञया तत्र प्रातिपदिकं प्रज्ञया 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 इत्यस्य प्रातिपदिकं प्रज्ञा तत्र परिचयः अजन्त आकारान्त स्त्रीलिङ्गशब्दः तस्य रूपाणि रमावत् चलन्ति अतः अत्र यथा तृतीया विभक्तौ एकवचने भवति रमया तथा एव तृतीया विभक्तौ वर्तते एकवचने प्रज्ञया पुनश्च पश्यन्तु सदशागमः अत्र पदं प्रातिपदिकं किं प्रातिपदिकम् अस्ति सदशागम पुनश्च परिचयः कः अजन्त अकारान्त पुल्लिङ्गशब्दः वर्तते तस्य रूपाणि रामवत् चलन्ति अतः प्रथमा विभक्तौ एकवचने यथा रामः भवति तथा अस्मिन् पदे वर्तते सदशागमः सदशागमः इत्यस्य पदस्य परिचयः एतत् पदं प्रथमा विभक्तौ एकवचने अस्ति एवम् अत्र स्थितिः वर्तते आगमैः आगमैः इत्यस्य प्रयोगः पश्यन्तु प्रातिपदिकं किं वर्तते आगम पश्यन्तु सदशागम इत्यस्मिन् पदे अपि आगम वर्तते अत्रापि आगम सुदन्तरूपेण आगतम् अस्ति अत्र तथा एव स्थितिः वर्तते केवलं वचनस्य भेदः अस्ति तत्र अजन्तकारान्त पुल्लिङ्गशब्दः तृतीया विभक्तौ बहुवचने भवति आगमैः रामवत् रूपाणि चलन्ति यथा भवति रामैः तथा भवति बहुवचने आगमैः सदृशारम्भः अत्र तथा एव रामवत् अजन्त अकारान्त पुल्लिङ्गशब्दः तस्य विशेष पुल्लिङ्गशब्दः वर्तते रूपाणि रामवत् अत्र प्रथमा विभक्ति एकवचनं वर्तते आरम्भसदृशोदयः इत्यत्रापि आरम्भसदृशोदयः अत्रापि प्रातिपदिकं सदृशोदय अजन्तकारान्त पुल्लिङ्गशब्दः तत्र प्रथमा विभक्तौ एकवचने अस्ति आरम्भसदृशोदयः आसीत् इति क्रियायाः आनयनम् अस्माभिः कर्तव्यम् तो तर्हि वयं दृष्टवन्तः एतेषां पदानां परिचयः अत्र ये पदानि आगतानि सन्ति तानि वस्तुतः तेषां कः परिचयः वर्तते तत्र पश्यन्तु अत्र एकां विशिष्टां वार्ताम् इदानीं वच्मि प्रज्ञया पश्यन्तु अत्र तृतीया विभक्ति एकवचनमस्ति परन्तु आगमैः इत्यत्र तृतीया विभक्तौ तृतीया विभक्तिः बहुवचनं वर्तते एतस्य कारणं किमस्ति पश्यन्तु अत्र प्रज्ञा इत्यस्य कृते भवति बुद्धिः अब बुद्धेः तु वचनत्वं नैव निर्दिश्यते साहित्ये शास्त्रे वा पुनश्च एकवचनान्ते एकवचने एव तस्य प्रयोगः भवति प्रयोगे परन्तु आगमः तु अनेकाः भवन्ति आगम इति शास्त्रं तो शास्त्राणि तु अनेकानि भवन्ति अतः शास्त्राणाम् अनेकत्वं तत्र दृश्यते लोके बुद्धेः तु प्रज्ञायाः अनेकत्वं तु नैव दृश्यते प्रज्ञायाः यः स्वरूपं वर्तते तदेव अस्ति सा एव अस्ति स्थितिः अतः आगम इति पदस्य प्रयोगः बहुवचनान्ते अस्ति प्रज्ञा इति शब्दस्य प्रयोगः एकवचनान्ते अस्ति प्रिय छात्राः
ध्यानेन शृण्वन्तु अत्र मां कीनां वार्तां, यतोहि अहं यद् वच्मि तत् अतीव सावधानतया श्रोतव्यम्। प्रयोगः प्रमुखः भवति। साहित्ये यदि प्रयोगः कस्यचित् शब्दस्य प्रयोगः नैव वर्तते तर्हि सः शब्दः अप्रयुक्तः अस्ति। यः शब्दः यस्मिन् अर्थे प्रचलितः नास्ति, प्रयोगे नास्ति, तस्य प्रयोगं करोति कविः यदि, तो काव्यशास्त्रकारः तत्र अप्रयुक्तदोषं कथयति। अतः साहित्ये शब्दानां प्रयोगः, शब्दानां प्रसिद्धिः, शब्दानां रूढिता, एतत् तिस्रः स्थितयः भवन्ति। पश्यन्तु, हन् धातु हिंसागत्योः इति द्वयोः अर्थयोः भवति, परन्तु तस्य प्रसिद्धिः हिंसायाम् अधिका अस्ति। एतदर्थं यदि वयं हिंस हन् इति धातोः यदा गत्यर्थे कुर्मः तस्य प्रयोगं निश्चयेन तत् अप्रचलितदोषः भविष्यति। यतोहि हन् इत्यस्य गत्यर्थे तस्य प्रयोगः साहित्ये नैव दृश्यते। तो साहित्ये यस्य शब्दस्य प्रसिद्धिः वर्तते, यस्य रूपेण येन रूपेण समागतः शब्दः, तेन रूपेण एव यदि अस्माभिः प्रयुज्यते स शब्दः, पुनश्च व्यवहारे प्रयुज्यते, लेखने प्रयुज्यते, अतः साहित्यसमाजं भवन्तं स्वीकरिष्यति। नो चेत् तत्र काव्यशास्त्रदृष्ट्या तत्र दोषः भवति। अतः शब्दाः तु अनन्ताः भवन्ति, अनेकाः भवन्ति, परन्तु शब्दानामपि प्रयोगः किं भवति? समाजानुकूलदृष्ट्या भवति। कस्य शब्दः कथं भूतः अस्माभिः करणीयः इत्येव साहित्यशास्त्रं निर्दिशति। व्याकरणशास्त्रं तु शब्दानां साधुत्वं प्रतिपादयति, परन्तु साहित्यशास्त्रं तेषां शब्दानां प्रयोगः अस्माभिः कथं करणीयः, कुत्र करणीयः, कथं रूपेण तेषाम् अभिव्यक्तिः भवेत् इति सर्वं तत्र निर्णयति। कः? किं? साहित्यशास्त्रम्। अतः सर्वैः साहित्यशास्त्रं निश्चयेन अध्येतव्यम्। यतोहि विना साहित्यशास्त्रं किं भवति? पदानां शब्दानां प्रयोगे कश्चन विकुशलः न भवति। तस्य एका कथा अस्ति बाणभट्टस्य उपरि। बाणभट्टस्य पुत्रद्वयम् आसीत्। तत्र एकः वैयाकरणः, एकः साहित्यशास्त्रविद् आसीत्। यदा कादम्बर्याः सम्पूर्तौ बाणभट्टः अक्षमः अभूत्, सः अचिन्तयत् यत् इयं कादम्बरी मदीया अतीव प्रिया रचना अस्ति, अतीव श्रेष्ठा रचना वर्तते, एतस्याः कदाचित् अहं सम्पूर्तिं न करिष्यामि, न कर्तुं भविष्यामि। अतः एतस्याः सम्पूर्तिः कथं भवेत् इति धिया सः स्वकीयौ द्वौ पुत्रौ आहूतवान्। प्रथमः यः पुत्रः आसीत् तं कथितवान् एकं पदं हिन्दीभाषायाः एकं वाक्यं दत्तवान्। प्रथमस्य कृते यः अग्रजः आसीत् तस्य कृते। तर्हि तस्य अनुवादः तेन अतीव स्खलितदृष्ट्या कृतः। वाक्यं तु अनुवाददृष्ट्या शुद्धमासीत्, व्याकरणस्य शब्दानां प्रयोगः तु अतीव कुशलतया तेन कृतः,
परंतु साहित्यम नैव तत्र आसीत्। जैसे हिंदी भाषायाम् आसीत् कि सूखा वृक्ष आगे खड़ा है, तस्य अनुवादः तेन कृतः शुष्कः वृक्षः वृक्षस्तिष्ठत्यग्रे, शुष्कः वृक्षस्तिष्ठत्यग्रे। बाणभट्टः एतत् वाक्यं श्रुत्वैव मनसि अचिन्तयत्, भोः मदीयां कादम्बरीं तु एषः शुष्कां करिष्यति। प्रतीयते यत् यतोहि अत्र अस्मिन् वाक्ये एतेन शुष्कशब्दस्य प्रयोगः कृतः। अतः सः उक्तवान्, भवान् गच्छतु, अपरं प्रेषयतु, स्वकीयम् अनुजं प्रेषयतु। यदा अनुजः समागतः, बाणभट्टः तमेव प्रश्नं कृतवान्। तो सः साहित्यविद् आसीत्। सः उत्तरं दत्तवान्, नीरसतरुरिह विलसत्यग्रे, नीरसतरुरिह विलसत्यग्रे। यदा बाणभट्टः एतं वाक्यं एतत् वाक्यं यदा श्रुतवान्, अतीव प्रसन्नः सञ्जातः। प्रथमेन पुत्रेण अपि अनुवादः कृतः, परन्तु शब्दानां प्रयोगः साहित्यदृष्ट्या नैव कृतः। द्वितीयेन साहित्यदृष्ट्या अपि, यानी शुष्कवृक्षेऽपि सरसतायाः दर्शनं कारितम्। अत्र शुष्कः और नीरस द्वयोः पदयोः तु अर्थः समानः एव, परन्तु शब्दे शब्दयोः भेदः अस्ति। तत्र नीरस इति पदं, नीरस इति शब्दः शुष्कत्वं प्रतिपादयितुमपि रस इति शब्दं स्वात्मनि न्यसति। तस्य पार्श्वे रसः तु अस्ति एव, यद्यपि सः नीरसः अस्ति, परन्तु रसेन, रसपदेन, रसशब्देन सह वर्तते। शुष्कः तु स्वयमेव यथा यस्य तस्य अर्थः तथा एव शब्दः, परन्तु नीरस इत्यस्मिन् नास्ति। तिष्ठति विलसति, अग्रे पुरः, एवं शब्दानां प्रयोगः भवति। तो साहित्यशास्त्रं शब्दानां प्रयोगे अतीव कुशलतां प्रददाति साहित्यशास्त्रम्। अतः साहित्यं सर्वत्रैव अध्येतव्यम्। पश्यन्तु, सरलता पाण्डित्यप्रदर्शने न भवति, सरलता तु शब्दगाम्भीर्ये भवति। सरलता तु शब्दगाम्भीर्ये भवति। सरलता तु तत्र शब्दस्य समानस्थितौ भवति। अतः पश्यन्तु, कालिदासस्य काव्ये भवन्तः सर्वे तादृशीं सरलतां द्रष्टुं शक्नुवन्ति। अत्र पश्यन्तु, यत् वक्तव्यमस्ति कवेः, तत् वक्तव्यं पाठकाः सारल्येन किं कुर्वन्ति? सारेण अवबुद्धाः भवन्ति, सारल्येन अवगच्छन्ति। अतः एतादृशं वैशिष्ट्यं वर्तते कालिदासे। अतः साहित्यशास्त्रे पदानां प्रयोगः प्रयोगे अतीव विशिष्टाः वार्ताः उक्ताः सन्ति काव्यशास्त्रकारैः। अत्र पश्यन्तु, एतत्तु अहं केवलं भवतां समेषां ज्ञानाय एव उक्तवान्, परन्तु अत्र पश्यन्तु, एतस्य श्लोकस्य का व्याख्या वर्तते? व्याख्या क्या अस्ति? पुनः दिलीपः, राजा दिलीपः, चक्रवर्ती सम्राट दिलीपः, आकारसदृशज्ञः, मूर्ति, आकार इति मूर्ति
शरीरस्य आकारः मूर्तिः। आकार इत्यस्य कृते मूर्तिशब्दस्य प्रयोगं कर्तुं शक्नुमः। मूर्ति सदृश तुल्य प्रज्ञः बुद्धिः। तो आकार सदृश प्रज्ञः इत्यस्य का व्याख्या भविष्यति? मूर्ति सदृश बुद्धि। समान रूपेण व्याख्यायां पश्यन्तु। यदि विग्रहं कृत्वा न कर्तुं शक्नुवन्ति तो यथा पदम् आगतं वर्तते तथा एव पर्यायशब्दं तत्र योजयतु। पर्याय शब्दान् योजयन्तु और अन्ते पश्यन्तु यत् पदमस्ति तस्मिन् कथं तत्र लिङ्गं किमस्ति और विभक्ति पुनः वचनं किमस्ति तथा योजयतु। पश्यन्तु यथा अहं कृतवान् आकार सदृश प्रज्ञः। इदानीम् आकार मूर्ति सदृश तुल्य अप्रज्ञः प्रज्ञः प्रथमाविभक्तौ एकवचने पुल्लिङ्गे अस्ति तो बुद्धि एवं वक्तव्यम्। तो आकार सदृश प्रज्ञः प्रज्ञया अप्रज्ञा इत्यत्र पश्यन्तु बुद्ध्या बुद्ध्या धिया एवं वक्मः। बुद्ध्या धिया सदृशागमः तुल्य सदृशागमः इत्यस्य तुल्य या समान आगम शास्त्र परिश्रम समान शास्त्र एवं अपि वक्तुं शक्नुमः। पुनश्च आगमैः इत्यस्य शास्त्रैः आगमैः इत्यस्य शास्त्रैः सदृशारम्भः सदृश समान कर्म आरंभ आरंभ इत्यस्य कृते कर्म अत्र बहुव्रीहि समासः वर्तते तर्हि कर्म कर्म भविष्यति। विशेषणत्वेन यदा आगमिष्यति तदा कर्म यदा स्वतन्त्ररूपेण आगच्छति तत्र कर्म। तो कर्म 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 यदा भवति तदा विशेषणत्वेन प्रयुक्तं भवति तत् शब्दः कस्यचित्। कर्म यदि आगच्छति चेत् तर्हि स्वतन्त्ररूपेण आगच्छति तस्य तत्पदं कस्यापि विशेषणं न भवति। अतः सदृशारम्भः इत्यस्य यदा वयं व्याख्यां करिष्यामः तदा किं भविष्यति? समान कर्म एवं भविष्यति। पुनश्च आरंभ सदृशोदय आरंभ इत्यस्य अर्थः कर्म सदृश समान उदयः सिद्धि कर्म सदृश सदृश सिद्धि कर्म समान सिद्धि आसीत्। एवं वयम् एतस्य प्रयोगम् एतस्य श्लोकस्य व्याख्यां करिष्यामः। वयं दृष्टवन्तः कृतवन्तः। अत्र कः आशयः पश्यन्तु। राजा दिलीपः दिलीपस्य विषये कालिदासः पूर्वम् उक्तवान् कथं भूतम् आसीत् सः तस्य शरीरं कीदृशम् आसीत्। पुनश्च और शरीरं यदि आसीत् तर्हि केवलं शरीरमेव नासीत् तस्मिन् बलम् आसीत् इति सर्वातिरिक्तसारेण सर्वतेजो विभाविना इति पूर्वस्मिन् श्लोके उक्तम्। अत्रापि इतोपि स्पष्टं करोति कालिदासः। इस राजा दिलीपस्य यथा शरीरस्य आकारः आसीत् तथा एव तस्य प्रज्ञा आसीत्। अत्र एवम् आशयः अस्ति। राज्यः दिलीपस्य यथा आकृतिः यथा आकारः शरीरस्य आसीत् तथा एव तस्य प्रज्ञा बुद्धिः आसीत्। एवं नासीत् कि सः अतीव उन्नतः विशालः अस्ति परन्तु बुद्धिः अल्पायु नास्ति एवं भवति न। साङ्कारिकायाम् उक्तं वर्तते सत्त्वं लघु प्रकाशकम् इष्टमुपष्टम्भक चलञ्चरज। सत्त्वस्य स्वरूपम् उक्तमस्ति बहु स लघु वर्तते
सत्वं लघु वर्तते, प्रकाशकं भवति। और तमः इत्यस्य स्थिति गुरुवर्णकं भवति, गुरु भवति, तत् भारी भरकम। अत्र तथा एव स्थिति नास्ति यत्र कि विशालः अति विशालः वस्तु वर्तते परन्तु बुद्धि एव नास्ति। ये बुद्धि नास्ति चेत् तर्हि कथं तेन शरीरेण, एवम् आशयः वर्तते। अतः राजा दिलीपस्य यथा आकृतिः शरीरस्य आसीत् तथा एव तस्य पार्श्वे प्रज्ञा बुद्धिः अपि आसीत्। और यथा प्रज्ञा आसीत्, यादृशी प्रज्ञा आसीत्, तादृशः एव शास्त्रेषु तस्य परिश्रमः आसीत्। तादृशः एव तस्य शास्त्रे परिश्रमः आसीत्। अर्थात् बुद्धिः अस्ति परन्तु बुद्धेः प्रयोगः न क्रियते चेत् तर्हि बुद्धिः कुण्ठिता भवति। अतः यथा बुद्धिः आसीत् तस्य पार्श्वे, यथा आकृतिः आसीत् तथा बुद्धिः आसीत्, और यथा बुद्धिः आसीत् तथा एव बुद्धेः प्रयोगः अपि तेन क्रियते स्म। अर्थात् तथा एव सः शास्त्राणाम् अध्ययनं करोति स्म। मनुष्य पश्यन्तु, आगमैः और यथा शास्त्रे अध्ययनम् आसीत्, शास्त्रेषु परिश्रमः आसीत् राज्ञा दिलीपस्य, तथा एव शास्त्रानुकूलमेव सः कार्याणि करोति स्म। शास्त्रेण यद् निर्दिष्टं, शास्त्राणि अधीत्यपि भवन्ति मूर्खाः, परन्तु तादृशी स्थितिः नासीत्। अत्र शास्त्राणि सः किं करोति स्म? सः कार्याणि अपि तथा एव करोति स्म। शास्त्रे यद् निगदितं, शास्त्रे यद् पठितं तदनुगुणमेव कार्ये अपि राजा दिलीपस्य प्रवृत्तिः आसीत्। द्वयोः भेदः न आसीत्। शास्त्रे यत् पठितं नैव क्रियते तथा, या तत् पृथक् कृत्वा क्रियते, नो, एवं नास्ति। शास्त्रे तु यत् निगदितमस्ति, यत् पठितमस्ति तदनुगुणम् एव पुनश्च इतोपि उत्तमं कर्तुम् इच्छति स्म दिलीपः। एवम् अस्ति तस्य स्थितिः। और आरंभ सदृशोदयः, और कर्मणि यथा परिश्रमेण शास्त्रनिर्दिष्टेन कर्मणि तस्य प्रवृत्तिः आसीत् तथा एव तस्य उदयः, सिद्धिः अपि आसीत्। सिद्धिः तस्य फलमपि आसीत्। अर्थात् पश्यन्तु, अतीव महत्वपूर्णः श्लोकः वर्तते। सिद्धिः कथम् अस्माकं जीवने आगच्छति? तस्य मूलं वर्तते बुद्धिः। बुद्धिः कुत्र भवति? भवति स्वस्थशरीरे। यदा स्वस्थशरीरं भवति तथा बुद्धिः भवति। स्वस्थशरीरे बुद्धिः, और बुद्धि एव सिद्धेः प्राप्तस्य मूलकारणं वर्तते। परन्तु बुद्धेः और सिद्धिश्च मध्ये किं किं करणीयं? बुद्धेः प्रयोगः विधेयः। बुद्ध्या अस्माभिः विषयाः अधीतव्याः,
विषयेषु तत्र शास्त्रेषु पुस्तकानाम् अध्ययने च अस्माभिः परिश्रमः करणीयः। अर्थात् बुद्धेः प्रयोगः संसारस्य विकृत विषयेषु अत्र नैव करणीयः, अपि तु शास्त्राणाम् उत्तमपुस्तकानाम् उत्कृष्टपुरुषचरितानाम् अध्ययने अस्माभिः बुद्धेः प्रयोगः करणीयः। अत्र एतस्मात् शिक्षापि अस्माभिः अत्र लभ्यते। एवं पुनश्च शास्त्राणाम् अध्ययनेन किं भवति, तत्र कर्मणि एव कथं प्रवृत्तिः भवेत्, कथं भूतः कर्म, कथं भूतं कर्म अस्माभिः विधेयम्, एवमपि चयनीयं भवति न। वयं सर्वम् अधीतं, परन्तु मत्कृते कीदृशं कर्म योग्यं वर्तते, कथं भूतं कर्म अस्माभिः करणीयं, नित्यं कर्म अनित्यं कर्म वा, पुनश्च कथं भूते कर्मणि अस्माकं प्रवृत्तिः स्यात्, तथा एव शास्त्राणाम् अध्ययनात् परमेव ज्ञानं भवति। पुस्तकानाम् अध्ययनात् परमेव एतत् सर्वं ज्ञानं भवति। यदा ज्ञानं भवति तदा एव वयं किं कुर्मः, उत्तमं कर्म चिनुमः। तथा एव यदा चिनुमः, तथा एव यदा परिश्रमं वयं कुर्मः, तदुगुणमेव सिद्धिः वयं प्राप्स्यामः। तो सिद्धेः प्राप्तिः किं, प्राप्तेः मूलम् अत्र किं वर्तते, बुद्धिः वर्तते। तो राज्ञः दिलीपस्य जीवने अपि पश्यन्तु, यथा तस्य आकृतिः आसीत् तस्य बुद्धिः अपि आसीत्। यथा बुद्धिः अपि आसीत् तथा एव शास्त्रे तस्य अध्ययनम् आसीत्। यथा शास्त्रे अध्ययनम् आसीत् तथा एव तेन एव प्रकारेण तस्य कर्म अपि आसीत्। यथा कर्म आसीत् तथानुरूपमेव तस्य फलं, तस्य सिद्धिः आसीत्। अतः एवं स्थितिः तस्य जीवने अस्ति। पश्यन्तु वर्तमानकाले जीवने किमस्ति, वयं सर्वे सिद्धिं प्राप्तुम् इच्छामः, परन्तु सर्वेषां जीवने सिद्धिः नैव आगच्छति। सिद्धिः अस्माभिः सर्वैः नैव लभ्यते। अन्ते च किं कुर्मः, अन्ते च स्वकीयं भाग्यं तत्र भर्सयामः, भगवन्तं भर्सयामः, ईश्वरं भर्सयामः। नैव एवं चिन्तयामः यत् सिद्धेः प्राप्तेः पूर्वम् अस्माभिः किं करणीयम्। यतोहि यथा कर्म तथा सिद्धिः भवति। कर्म यदा उत्तमं न भवति तथा सिद्धिः नैव भवितुं शक्नोति। अतः उत्तम सिद्धेः प्राप्ते, उत्तम सिद्धेः कृते उत्तमा बुद्धिः स्यात्, उत्तमम् अध्ययनं स्यात्, उत्तमं कर्म स्यात्, तदनुगुणमेव सिद्धिः अस्माकं जीवने आगमिष्यति। अतः अतीव विद्यार्थिनां कृते अयं श्लोकः अतीव शिक्षप्रदः वर्तते। इदानीं वयम् अस्य श्लोकस्य हिन्दीभाषायां सरलार्थं, हिन्दीभाषायाम् अर्थम् अस्य श्लोकस्य ज्ञास्यामः। प्रिय विद्यार्थियों, इस श्लोक में कालिदास ने बहुत ही अच्छे अच्छे विशेषण राजा दिलीप के लिए दिए। उन्होंने ये बताया है कि बुद्धि थी। जीवन में लोक में देखा जाता है कि जैसे बहुत लंबे चौड़े लोग होते हैं तो उनकी आकृति के समान उनकी मति नहीं होती, लेकिन राजा दिलीप के जीवन में ऐसा नहीं है। जो पूर्व श्लोक में उन्होंने बताया कि उनका जीवन, उनका शरीर बहुत लंबा था, उनकी छाती चौड़ी थी और बहुत तेज था। बुद्धि जो थी वो, और जितनी बुद्धि थी
उस बुद्धि का प्रयोग सांसारिक विषयों प्रपंचों में प्रयोग नहीं करते थे, और उसका प्रयोग अध्ययन में, शास्त्र अध्ययन में। इसके बाद जो है, और जैसे शास्त्र उन्होंने अध्ययन किया है, तो शास्त्र के अध्ययन में जो निर्दिष्ट, जो निर्देश उन्हें, जो नियम प्राप्त हुए हैं, उन नियमानुकूल कर्मों का चयन करते हुए उत्तम कर्मों का चयन करते थे, उत्तम कर्म करते थे। उससे अधिक प्रयास करते थे कि हम अच्छे और अधिक कर्म ऐसे करें जिससे हमारी प्रजा का और हमारा ऐहिक और पारलौकिक जीवन उत्तम और परिशुद्ध हो। ऐसे जीवन, ऐसे कार्यों का चयन करके उसको उतने परिश्रम से करने की चेष्टा करते थे, और जैसा उनका कार्य होता था उसी के समान ही उनको सिद्धि प्राप्त होती थी। पता लगा कि कर्म बहुत उत्कृष्ट किया, फल अल्प हो गया, ऐसा नहीं। जितना उत्कृष्ट कर्म होता था उसी उत्कृष्ट कर्म के आधार पर उनको फल की प्राप्ति होती। तो ऐसा जीवन है। तो अंत में देखो, सिद्धि कहा, फल, फल तो अंत में ही मिलता है, और शुरू से बुद्धि का ही प्रयोग करना पड़ता है। तो ये क्रम है, बहुत ही सुंदर क्रम है। तो पहली बात तो आकार से बुद्धि को जोड़ा, क्योंकि जब स्वस्थ शरीर होगा तो बुद्धि होगी, स्वस्थ शरीर में बुद्धि होगी, जब बुद्धि होगी तो उसका प्रयोग हमें अध्ययन में लगाना पड़ेगा। जब अध्ययन में लगाएंगे तो क्या होगा, अध्ययन के बाद, शास्त्रों के अध्ययन के बाद हमें ज्ञान होगा कि हमारा कर्म क्या है, हमें किस प्रकार के कर्म करने चाहिए, इसका हमें ज्ञान होगा, और कितना कर्म करना चाहिए और कैसे करना चाहिए। जब हम इसका ज्ञान होगा तो फिर हम कर्म करेंगे और तदनुकूल परिश्रम करेंगे, तभी हमें फल की प्राप्ति होगी। तो प्रिय विद्यार्थियों, अपने जीवन में पहले फल की मत सोचना। अब आप जिस जीवन में हैं, जिस स्टेज में हैं, जिस अवस्था में हैं, आप अध्ययन करते जाइए, शास्त्रों का आलोडन विलोडन करने चाहिए। ये भूल जाइए कि हम डीएम बनेंगे, एसपी बनेंगे, या शिक्षक बनेंगे, या प्रोफेसर बनेंगे, कुछ भी बनेंगे, ये भूल जाइए। आप लगा दीजिए अपने आप को अध्ययन में, लगा दीजिए आप अपनी बुद्धि को कर्म में, और इतना मग्न हो जाइए कि आपको उस फल की दिशा ही नहीं रहे। वो तो आपका कर्म स्वयं निर्धारित कर देगा कि आप क्या बनेंगे। तो आज की कक्षा बस यहीं तक। इसमें अनुष्टुप छंद है और एकावली अलंकार का प्रयोग हुआ है। एकावली अलंकार का प्रयोग इसलिए यहाँ पर कहा जाता है क्योंकि आप देख रहे हैं कि एक क्रम है, एक अवली, एक पंक्ति बन रही है। एक शब्द को कहने से दूसरा का संबंध, दूसरे का तीसरे से संबंध, तीसरे का चौथे से संबंध, इस प्रकार एक अवली, एक पंक्ति बन रही है, और सभी का एक जो है एक जुड़ा हुआ अर्थ प्रतीत हो रहा है। तो यहाँ पर एकावली अलंकार का प्रयोग हुआ है और अनुष्टुप छंद है। तो आइए बस जो है इस कक्षा को यहीं पर जो है संपूर्ण करते हैं। इसको